शङ्करं शङ्कराचार्यं केशवं बादरायणं सुप्रभातकृतो वन्दे भगवन्तौ पुनः पुनः ईश्वरो गुरात्मेति मूर्तिभेदविभागिने व्योमव्याप्तदेहाय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। अस्यां सभायां उपस्थिताः सर्वेपि विद्वांसः भवन्तः जानन्ति एव अस्माकम् इयं त्रयोदशी शाकासभा प्रतिपक्षं भवति। बहुभ्यः वर्षेभ्यः सम्प्रति श्रावणमासस्य शुक्लपक्षस्य इयं त्रयोदशी शाकासभा वर्तते। सभायाः यत्र बहूनां विज्ञानां तत्र विचाराय समवेतता भवति तदा सभा उच्यते। तथा च सभायां विचाराय कश्चन विचारः समायाति तस्य विचारस्य बहुभ्यां प्रतिपक्ष एवञ्च उत्तरपक्षाभ्यां तस्य निर्णयः जायते इति प्रायालोके दृश्यते। इयं रीतिः। इदानीं श्रावणमासस्य इयं या त्रयोदशी शाकासभा वर्तते। अस्याः सभायाः अत्यन्तं वैशिष्ट्यं वर्तते। यतोहि इतः द्वितीयदिवसे श्रावणी पूर्णिमा वर्तते। तदानीं समेषां द्विजातीनां शुक्ल तत्र यजुर्वेदीयानां तत्र श्रावणी भवति पाकरमिति कथ्यते। पृथक् पृथक् तिथौ तत्र निर्णीतः वर्तते यजुर्वेदीयानां कदाचित् एवं सामवेदीयानां तथा पृथक्तया भवति। एवं तदनन्तरं शास्त्रदृष्ट्या अनध्यायः भवति। तदनन्तरं पठनपाठनं भवति। न्यूनातिन्यूनं पञ्चदिवसात्मकः अनध्यायः वेदस्य। मुख्यम् अध्ययनं तु वेदाध्ययनमेव। यतोहि अध्ययनशब्दस्य अर्थः गुरुमुख उच्चारणानुकूल उच्चारणम् इति। तदेव अध्ययनम् इत्युच्यते। स्वाध्यायो देतव्यः तत्र अयमेव अर्थः आचार्यैः निर्णीतः। एवं स्वाध्यायपदवाक्यं यद्यद्धनं तत्तु प्रायः वेदे एव उपलभ्यते। तदुपकारकत्वात् वेदाङ्गेषु अपि स्वाध्यायशब्दस्य प्रयोगः उच्यते। अतः अस्य स्वाध्यायपदवाक्यस्य अङ्गभूतस्य एवमस्ति। तथा च अस्य
कार्यक्रमस्य निर्विघ्नता संसिद्ध्यर्थं यथा अस्माकं परम्परा वर्तते तां परम्पराम् अनुसृत्य तत्रादौ वैदिकमङ्गलाचरणम् अनुष्ठातुम् अहम् आकारयामि शिवप्रसाद शुक्ल महोदयम्। हरि ओम। श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरि ओम। गणनाथ सरस्वती रविशुक्र बृहस्पति पंचैतां संस्मरे नित्यं वेदवाणीं प्रवर्तये। हरि ओम। अग्नेनायासुपधाराये अस्मान् विषवा नीतेव वायुना निब्धितवान् जूयोध्यसमज्जुहुराडमेनो भूयिष्ठान्ते नाम उक्तिं विधेम। हरिः ओम। श्रीवेदपुरुषाय नमः। इदानीं वैदिकमङ्गलाचरणं सम्पन्नम्। अतः